वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशाला पक्षतः सर्वेषां सर्वासां च कृते स्वागतं सुस्वागतं व्याहरति प्रोफेसर किशोरचंद्र पाढ़ी। इदं त्रयोदशपत्रं पाठ्यः ग्रन्थः लघुशब्देन्दुशेखरः। लघुशब्देन्दुशेखरस्य कारकप्रकरणे तत्र कर्मणा यमभिप्रैति ससंप्रदानं रुच्यार्थानां प्रियमाणः इति सूत्रद्वयं समाश्रित्य अद्य व्याख्यानं क्रियते। आदौ पाठस्य मुख्यांशाः एवं भवन्ति। सूत्रार्थः कर्मपद उपात्तस्य फलं क्रियया यमभिप्रैति सोऽपि संप्रदानं यजेः कर्मणः करणसंज्ञा संप्रदानस्य च कर्मसंज्ञा। रुच्यर्थानां सूत्रस्य अर्थः सूत्रे प्रियमाण ग्रहणस्य प्रयोजनम्। आदौ कर्मणा यमभिप्रैति ससंप्रदानम् इति सूत्र विषये चर्चा करिष्यते। आदौ उपक्रमः। इदं संज्ञासूत्रम् अनेन सूत्रेण संप्रदान संज्ञा विधीयते। लघ्वर्थं संज्ञाकरणं संज्ञानाम यतो न लघीयः। संप्रदानम् इति महासंज्ञा स्वीकारात् अन्वर्थ संज्ञा विज्ञायते। अर्थात् सम्यक् प्रदीयते अस्मै इति संप्रदानम्। तेन स्वस्वत्व निवृत्तिपूर्वक परस्वत्व उत्पत्ति अनुकूल व्यापारो दाधात्वर्थः। एवंच यत्र पुनः न ग्रहणाय दीयते तत्रैव दान क्रिया कर्मणा संबंधुम इष्टस्य संप्रदान संज्ञा विधीयते। यथा विप्रायगाम ददातीति। परंतु इदं वृत्तिकारस्य मतम्। संप्रदानस्य अन्वर्थ संज्ञा स्वीकारे भाष्यकारस्य आग्रहो नास्ति। खंडिकोपाध्यायः शिष्याय चपेटां ददातीति वाक्यं पतंजलिना प्रयुक्तम्। अत्र वाक्ये शिष्याय इत्यत्र चतुर्थी विभक्तेः प्रयोग दृश्यते। संप्रदानस्य अन्वर्थ संज्ञा स्वीकारे शिष्याय इत्यत्र चतुर्थी न स्यात्। किमर्थम् इति चेत् तत्र स्वस्वत्व निवृत्तिपूर्वकं परसत्व उत्पादनं नास्ति। अतः भाष्य वचन विरोधात् अन्वर्थ संज्ञा न स्वीकरणीया। अतः क्रियामात्र कर्म संबंधाय क्रियायाम् उद्देश्यं यत् कारकं तत्संप्रदानम् इति नागेशेन सिद्धान्तितम्। यथा ब्राह्मणाय गां ददातीत्यत्र दान क्रिया कर्मीभूत गो संबंधाय ब्राह्मणो दान क्रियायां भवति उद्देश्य। अधुना सूत्रार्थः विवेच्यते। कर्मणा तृतीयान्तं पदम्। अत्र करणे तृतीया यम द्वितीयान्तम् अभिप्रैति तिङन्तं क्रियापदम् सह प्रथमान्तम्
संप्रदानं प्रथमान्तम् अत्र कारके इति अधिकारो वर्तते। तथा च दानस्य कर्मणा यम अभिप्रैति स संप्रदान संज्ञः स्यात् इति सूत्रार्थ संपन्ना। दान क्रिया कर्मणा कर्ता यम अभिप्रैति नाम इच्छति अर्थात संबंधाति अथवा इप्सति तत्कारकम संप्रदान संज्ञं स्यात् इति अर्थः। दानस्य कर्मणा दाधात्वर्थदान क्रियायाः कर्मणा इति अत्र दान क्रिया धात्वर्थ क्रिया मात्रस्य उपलक्ष्यणम्। अतः रजकाय वस्त्रं ददाति इति प्रयोगः साधुः। अत्र दाधातुः अधिनिकरणत्वम् अर्थः। अधिनिकरणत्वं च कथं न मल नासन फलं स्थापनम्। अधुना सूत्रस्य उदाहरणं प्रस्तूयते। विप्राय गां ददाति इति अस्य सूत्रस्य उदाहरणम्। अत्र वाक्ये कर्तृपदं नास्ति। राजा इति कर्तृपदम् अध्याह्रियते। स्वस्वत्व निवृत्तिपूर्वक परसत्वानुकूल इच्छारूपा क्रिया वर्तते। अत्र तस्याः क्रियायाः फलाश्रयत्वेन कर्म भवति गौः इति। अभिसंबंध क्रियां प्रति कर्मणः करणत्वम्। तथा च दान क्रिया कर्मणा गवाकर्ता राजा यम विप्रम इच्छति संबंधाति इप्सति वा तस्य विप्रस्य संप्रदान संज्ञा सिद्धा वर्तते। विप्रम उद्दिश्य गोदानं क्रियते। अतः उद्देश्यं च चतुर्थ्यर्थः संगच्छते। अतएव वैयाकरणभूषण सारे कौण्डभट्टेन उक्तम् उद्देश्य चतुर्थ्यर्थः इति। विप्रसंप्रदानक गोकर्मक दानम् इति वाक्यार्थः। शिष्याय चपेटां ददाति इत्यत्र कथं चतुर्थी इति शंका याति। महाभाष्ये खंडिक उपाध्यायः शिष्याय चपेटां ददाति इति वाक्यं पतंजलिना प्रयुक्तम्। अत्र वाक्ये शिष्याय इत्यत्र चतुर्थी विभक्ति। दानं च पुनर्ग्रहणाय स्वस्वत्व निवृत्ति पूर्वकं परसत्व उत्पादनम्। परंतु शिष्याय चपेटां ददाति इत्यत्र एतादृशस्य दानस्य संप्रदानस्य अभावात् संप्रदान संज्ञा न प्राप्नोति। यदि संप्रदान संज्ञा न स्यात् तर्हि चतुर्थी संप्रदान इति सूत्रेण चतुर्थी विभक्ति अपि नैव भविष्यति इति शंका आगच्छति। अत्र समाधानं क्रियते। महाभाष्यकारेण शिष्याय चपेटां ददाति इति प्रयोगः कृतः। धात्वर्थ क्रियामात्रस्य उपलक्षण स्वीकारात् न दोषः। अत्र संयोग विशेषानुकूल व्यापारार्थकः दाधातुः। चपेट भवति कर्मपदम्। दाधात्वर्थ संयोगानुकूल व्यापार निरूपित चपेटाकर्मणा संबंध उद्देश्यत्वात् शिष्यस्य संप्रदान संज्ञा सिद्ध्यति। चपेट संयोगजन्य दुःखाश्रयः शिष्यो भवतु इति इच्छया संबंधम् उद्देश्यस्य शिष्यस्य
संप्रदान संज्ञा सिद्धा। एवं च दाधातोः अभावेपि संप्रदान संज्ञा भवति। यथा विघ्न विघाताय कृतं मंगलम शिष्य शिक्षायै निबध्नाति इति वाक्यं नागेशेन लघु शब्देन्दु शेखर ग्रंथस्य मंगलाचरण प्रसंगे व्यवहृतम्। अत्र दाधातोः अभावेपि विघ्न विघाताय इत्यत्र संप्रदान संज्ञा विहिता। अत्र निपूर्वक बंधधात्वर्थ निबंधन क्रिया निरूपित मंगल कर्मणा संबंधम उद्देश्यत्वात् विघ्न विघाताय इत्यत्र संप्रदान संज्ञा भवति। अत्र कर्मणा संबंधः कीदृशः इति विचारः करिष्यते। कर्मणा संबंधः स्वसत्वादि रूपः। विप्राय गां ददाति इति वाक्ये दाधात्वर्थ दान क्रिया निरूपित गोकर्मणः विप्रेण सह स्वत्व संबंधः। अर्थात विप्रः अस्याः गौः स्वामी संजातः। शिष्याय चपेटां ददाति इति वाक्ये चपेटा शिष्ययोः संयोग संबंधः। मंगल कर्म विघ्न विघातयोः विनाश्य विनाशक भाव संबंधः। एवं प्रकारेण संबंधः कल्पनीयः। सूत्रे कर्मपद उपातस्य फलं विविच्यते। दाधात्वर्थ दान क्रियायाः निरूपित कर्मणा यम संबंधुम इच्छति तत्संप्रदान संज्ञं भवति इत्यर्थः। अत्र क्रियायाः ग्रहणं भवति। अतः कर्मणा यम अभिप्रैति स संप्रदान संज्ञं भवति इत्यर्थः। अत्र तु क्रियायाः ग्रहणं भवति। अतः कर्मणा यम अभिप्रैति स संप्रदानम इति सूत्रस्य स्थाने क्रियया यम अभिप्रैति स संप्रदानम इति सूत्रम करणीयम इति प्रश्नः समुदेति। वस्तुतः क्रियया संबंधम उद्देश्य संप्रदान संज्ञा विधाने विप्राय गां ददाति इत्यत्र गोकर्मणोऽपि संप्रदान संज्ञा प्राप्नोति। यतोहि गोकर्मणः दान क्रियया साकं कर्मता निरूपकत्व संबंधो वर्तते। सूत्रे कर्म ग्रहणाभावे कर्मणः उद्देश्यतया अंतरंगत्वात् कर्मणः एव संप्रदान संज्ञा स्यात् इति नागेशेन उक्तम्। अर्थात क्रियाकर्मणोः संबंधः अंतरंगः। अतः कर्मणः संप्रदान संज्ञा वारणाय सूत्रे कर्मणा इति पदम् उपन्यस्तम्। यतः कर्म फलेन अभिसंबंधुम इष्टम विप्रस्तु फलाश्रयेण अभिसंबंधुम इष्टम इति बहिरंगः। एवं च निर्णायक वचनाभावे कदाचित् संप्रदान संज्ञा प्रयुक्ता चतुर्थी विभक्ति कदाचित् कर्मत्व प्रयुक्ता द्वितीया विभक्ति स्यात्। इत्थं विकल्पापत्ति स्यात्। अतः कर्मणा इति पदस्य उपदेशः
सूत्रे नागेशेन कृतः इति नैव उच्यते। सूत्रे पाणिनिना कर्मणा इति पदस्य उपदेशः कृतः, अस्य सार्थक्यं नागेशेन प्रतिपादितम्। सूत्रे यं सः इति उपदेशस्य प्रयोजनम् उपस्थाप्यते। कर्मणा यम अभिप्रैति ससंप्रदानम इति सूत्रे यम स इति उपदेशः कृतः। यम स इति उपदेशाभावे क्रिया निरूपित कर्मणा यस्य संबंधः तस्य संप्रदान संज्ञा स्यात्। तेन कर्तुः संप्रदान संज्ञापत्ति रूपः दोषः समापत्तते। अतः यम स इति उपदेशः आवश्यकः। सूत्रे यम सः इति उपदेशः व्यर्थः इति शंका। अस्मिन् सूत्रे यम सः इति उपदेश पदाभावे प्रधानीभूत व्यापाराश्रयस्य कर्तृसंज्ञा एवं च संप्रदान संज्ञा इति द्वयोः संज्ञयोः प्राप्तिर्भवति। परन्तु कर्तृसंज्ञया संप्रदान संज्ञायाः बाधो भवति परत्वात्। अतः यं स इति उपदेश पदाभावेपि न कोऽपि दोषः इति पुनरपि शंका उदेति। अत्र समाधानं क्रियते। वस्तुतः कर्तृसंज्ञा अकर्मक स्थले चरितार्था। अतः सकर्मक स्थले कर्तृसंज्ञया संप्रदान संज्ञायाः वाधो न संभवति। अतः दानकर्तुः संप्रदान संज्ञा वारणाय यम स इति उपदेशः कर्तव्यः। कर्तृत्वाभावे गोः कथं कर्मत्वम् इति शंका आगच्छति। संप्रदान संज्ञया कर्तृसंज्ञायाः बाधे राजा गां ददाति इति वाक्ये गो इत्यस्य कर्म संज्ञा न भविष्यति। यतो हि कर्तुः ईप्सिततमस्य कर्म संज्ञा भवति न तु संप्रदानस्य। अत्र समाधानं क्रियते। यम स इति उपदेश पदाभावे राजा विप्राय गां ददाति इत्यत्र राज्ञः संप्रदान संज्ञा विधाने गोः कर्म संज्ञा न भवति इति चिंता न करणीया। यतो हि गो इत्यस्य कर्म संज्ञा भवत्येव। कर्तुरीप्सिततमं कर्म इति सूत्रे कर्तृपदं न कर्तृसंज्ञा परकं किंतु स्वतंत्र उपलक्ष्यकम्। तथा च राजा दान क्रियायां स्वतंत्र। अतः स्वतंत्रत्वात् ईप्सिततमस्य गोः कर्म संज्ञा सिद्धा भवति। स्वातंत्र्यं च धात्वर्थ प्रधानीभूत व्यापारश्रयत्वम्। अत्र स्वतंत्र उपलक्ष्यकत्वे प्रमाणं प्रस्तूयते। स्वतंत्र उपलक्ष्यक स्वीकारात् एव सार्थात् हीयते इत्यत्र कर्मणि लकारः सिद्ध्यति। अर्थात् सार्थ एनं जहाति इति वाक्ये कर्मणि प्रत्यये अयं सार्थात् हीयते इति प्रयोगस्य उपपत्ति भवति। सार्थ शब्दस्य को अर्थः? सार्थश्च मनुष्य समुदायः। समुदायश्च समुदाय अवयव अभिन्नो अयम्
अपि तत्समुदाय अवयवः इति सार्थस्य अपदानत्वेपि निरुक्त स्वातंत्र्यं सार्थस्य अस्त्येव। अतः कर्मणि प्रत्यये अयं सार्थात् हीयते इति प्रयोगः सुपपन्नः। अर्थात हीयते इत्यत्र सार्थस्य धात्वर्थ प्रधान व्यापाराश्रयत्वेपि अपादाने चाहीय रूह इति ज्ञापकात् कर्म प्रत्ययान्ते ही धातु योगे अपदानत्वम् सार्थेन त्यज्यते अयम् इति अर्थः। अत्र कर्म संज्ञायां कर्तृपदं स्वतंत्र उपलक्ष्यकम्, अतः कर्मणि लकारः सिद्धः। क्रियया यम अभिप्रैति शोपि संप्रदानम् इति एकं वार्तिकम् अंगीकृतम्। कर्मणा यमभिप्रैति ससंप्रदानम् इति सूत्रेण सकर्मक स्थले संप्रदान संज्ञा विधीयते। अकर्मक क्रिया उद्देश्यस्य संप्रदानत्वं न प्राप्नोति। अतः क्रियया यम अभिप्रैति सोपि संप्रदानम् इति वार्तिकं पठितम्। उदाहरणं यथा पत्ये सेते। अत्र शयन क्रियया पति संबंधुम इच्छति इति अर्थः। अनेन वार्तिकेन पति इत्यस्य संप्रदान संज्ञायां चतुर्थी भवति। एवं च अकर्मक क्रिया उद्देश्यस्य संप्रदान संज्ञा विधानार्थं वार्तिकमिदं स्वीकृतं। तादर्थ्ये चतुर्थी वाच्या इति सिद्धे संप्रदान संज्ञा विधानं व्यर्थम् इति शंका उदेति। तस्मै कार्याय इदं तदर्थं नाम कारणम्। तस्य भावः तादर्थ्यम्। अत्र शेय प्रत्ययेन उपकारकत्वरूपः संबंधो अभिधीयते। यथा युपायदारु इत्यत्र तादर्थ्ये चतुर्थी वाच्या भवति, तथैव विप्राय गां ददाति इत्यत्र तादर्थ्ये चतुर्थी संभवति। गौः विप्राय इति विवक्षायां तादर्थ्ये चतुर्थी विधानं भवतु। एवं च कर्मणा यमभिप्रैति ससंप्रदानम् इति संप्रदान संज्ञा विधान सूत्रं न करणीयम्। तथा च चतुर्थी संप्रदाने इति सूत्रमपि नावश्यकम् इति शंका आगच्छति। अधुना समाधानं प्रस्तूयते। संप्रदान संज्ञा पूर्वक चतुर्थी विधाने क्रियाकारक संबंधो अवगम्यते। एवं च विप्राय गां ददाति इत्यत्र क्रियायाम् अन्वयो भवति। संप्रदान संज्ञा विधाने दास गोघ्नौ संप्रदाने इति सूत्रेण दासो गोघ्न शब्दयोः सिद्धिर्भवति। संप्रदान कारके दास गोघ्न शब्दयोः निपातनात् सिद्धिर्भवति। दासन्ति तस्मै दासः, गम्हन्ति तस्मै गोघ्नः इति। संप्रदान संज्ञायाः सत्त्वे तु विप्राय गां ददाति दानियो विप्रः इति वाक्यात् विप्र संप्रदानकं दानं दान संप्रदान अभिन्नो विप्रः इत्यादिरीत्या बोध भवति। परंतु तादर्थ्ये चतुर्थी स्वीकारे
विप्रार्थकम गोकर्मकम दानम इति बोधः स्यात्। अतः तत्संप्रदानकम दानम इति बोधार्थम संप्रदान संज्ञा विधायकम सूत्रम आवश्यकम इति हेलाराजोपि स्वीकरोति। एवंच हरये रोचते इत्यत्र तादर्थ्ये चतुर्थी न प्राप्नोति तत्र चतुर्थी विधानाय चतुर्थी संप्रदाने इति सूत्रम अपि आवश्यकम। यजेह कर्मणः करणसंज्ञा संप्रदानस्य च कर्मसंज्ञा इति एकं वार्तिकम् अस्ति। अत्र कर्म तृतीयार्थः, संप्रदानं द्वितीयार्थः। यजधात्वर्थ क्रियानिरूपित कर्मणः करणसंज्ञा भवति। यजधात्वर्थ क्रियानिरूपित संप्रदानस्य कर्मसंज्ञा विधीयते अनेन वार्तिकेन। उदाहरणं यथा पशुना रुद्रं यजते, पशुं रुद्राय ददाति इति अर्थे कर्मणः पशोः करणसंज्ञा भवति। तेन तृतीया विभक्तिः रुद्राय इत्यत्र संप्रदानत्वेन चतुर्थी प्राप्ता। किंतु अनेन कर्मसंज्ञा विधानेन तु द्वितीया। अत्र वार्तिके दानार्थक यजधातुः गृह्यते, पूजार्थक यजधातुः न ग्रहणीयः। पूजार्थत्वे तु पशोः करणत्वं न्यायसिद्धम्। करणे तृतीया विभक्तौ पशुना यजेत इति प्रयोगः उपपद्यते। वार्तिकमिदं न करणीयम्। अस्य छन्दोमात्र विषयत्वम् अस्ति। छन्दसि बहुलं व्यत्ययो बहुलम् इत्यादिना अस्य प्रयोगस्य सिद्धत्वात् वार्तिकमिदं प्रत्याख्यातम्। इत्थं कर्मणा यमभिप्रैति ससंप्रदानम् इति सूत्रं व्याख्यातम्। अधुना पाठ्यांशः उपस्थाप्यते। संप्रदान संज्ञा विधायकं सूत्रम् इदं दानस्य कर्मणा यम अभिप्रैति संबंधुम् इप्सति सह संप्रदान संज्ञः स्यात्। स्वस्वत्व निवृत्ति पूर्वक परस्वत्व उपादानम दाधात्वर्थ। दान क्रिया धात्वर्थ क्रिया मात्रस्य उदाहरणम्। अतः शिष्याय चपेटां ददाति इत्यत्र शिष्यस्य संप्रदान संज्ञा सिद्ध्यति। दाधातुः प्रयोगाभावेपि संप्रदान संज्ञा सिद्ध्यति। सूत्रे कर्मपदस्य अभावे कर्मणः एव संप्रदान संज्ञा स्यात्। संप्रदान संज्ञा विवक्षायां रजकाय वस्त्रं देहि, संबंधि विवक्षायां रजकस्य वस्त्रं देहि। अत्र सूत्रे सकर्मक क्रिया उद्देश्यस्य संप्रदान संज्ञा विधीयते। अकर्मक क्रिया उद्देश्यस्य संप्रदान संज्ञा विधानाय क्रियया यम अभिप्रैति सोपि संप्रदानम् इति वार्तिकं विरचितम्। तादर्थ्ये चतुर्थ्या अस्य संप्रदान संज्ञा सूत्रस्य न गतार्थता। अधुना यत् द्वितीयं सूत्रम् अस्ति रुच्यर्थानां प्रियमाणः तद्विषये चर्चा क्रियते। आदौ उपक्रमः। यद्यपि मुख्यतया कर्मणा यमभिप्रैति ससंप्रदानम् इति संप्रदान संज्ञा विधायकं सूत्रं प्रणीतं पाणिनिना, तथापि बहुनी संप्रदान संज्ञा विधायकानि सूत्राणि तानि प्रणीतानि। भिन्नान् धातून् समाश्रित्य
भिन्नानि सूत्राणि विरचितानि दाधातु जोगे संप्रदान संज्ञा विधानाय पूर्वं सूत्रं निर्मितं रुच्यर्थानां धातूनां योगे संप्रदान संज्ञा विधानाय रुच्यर्थानां प्रीयमाणः इति सूत्रं कृतं पाणिनिना। अधुना सूत्रार्थः विवेच्यते। इदं संज्ञा सूत्रं रुचिः अर्थो येषां ते रुच्यर्था धातवः तेषां रुच्यर्थानां कारके इति अधिकारो वर्तते। कर्मणा यम अभिप्रैति स संप्रदानम इति सूत्रात् संप्रदान पदम अनुवर्तते। प्रियमाणः इत्यत्र कर्मणि सनच् प्रत्ययः प्रीत्याश्रयः इत्यर्थः। प्रसन्नताम् अनुभूयमाना व्यक्ति। तथा च रुच्यर्थानां धातूनां प्रयोगे प्रियमाणो अर्थः संप्रदान संज्ञः स्यात् इति सूत्रार्थः। विषयता संबंधेन प्रीत्याश्रयकर्तृक व्यापारो रुचधात्वर्थः। सूत्रस्य उदाहरणं प्रस्तूयते। हरये रोचते भक्तिः इति उदाहरणमस्य। पूज्येषु अनुरागः भक्तिः हरिं प्रीणयति इत्यर्थः। हरेः विद्यमाना या प्रीतिः तस्याः प्रीतेः कर्त्री भवति भक्तिः। प्रीत्याश्रयो हरिः। अतः रुच्यर्थानां प्रियमाणः इति सूत्रेण हरेः संप्रदान संज्ञा भवति। अतः चतुर्थी संप्रदाने इति सूत्रेण चतुर्थी विभक्तौ हरये रोचते भक्तिः इति वाक्यं सिद्धं भवति। वस्तुतः फलाश्रयत्वात् अर्थात प्रीत्याश्रयत्वात् हरेः कर्म संज्ञा प्राप्नोति। अतः प्राप्तां कर्म संज्ञां बाधित्वा संप्रदान संज्ञा विधानार्थं रुच्यर्थानां प्रियमाणः इति सूत्रं प्रणीतं पाणिनिना। भक्तम् अभिलष्यति हरिः इति वाक्ये हरेः कथं न संप्रदान संज्ञा इति शंका आगच्छति। भक्तिम् अभिलष्यति हरिः इति वाक्ये लस् धातुः प्रीत्यनुकूल व्यापारार्थः। अतः प्रीत्याश्रयस्य हरेः रुच्यर्थानां प्रियमाणः इति सूत्रेण संप्रदान संज्ञा प्राप्नोति इति शंका आगच्छति। अधुना समाधानं क्रियते। वस्तुतः लस् धातुः न रुच्यर्थकः। अनयोः अर्थगत भेदो दृश्यते। विषयता संबंधावच्छिन्न प्रीत्यनुकूलः प्रीति समानाधिकरणो यो व्यापारः स रुचधात्वर्थः। प्रीत्यनुकूलः प्रीति व्यधिकरणो यो व्यापारः स अभिलषते अर्थः। अतः अन्य कर्तृक अभिलाषो रुचिरिति लिखितेन उक्तम्। अभिलष्यति कर्मापेक्षया अन्यत् अभिलष्यति कर्म तत्कर्तृक इत्यर्थः इति नागेशेन उक्तम्। अर्थात अन्यः कर्ता यस्य कर्ता भिन्नः प्रीतिः फलाश्रयो भिन्नः एतादृशः अभिलाषः सकर्मक रुचिधातुः। प्रीत्याश्रयः यः स एव कर्ता इति अभिलष धातुः अर्थः। भक्तिम् अभिलष्यति इति सूत्रेण हरिरित्यत्र संप्रदान संज्ञा न भवति। सूत्रे प्रियमाण ग्रहणस्य प्रयोजनम् उपस्थाप्यते। सूत्रे
प्रियमाण पदस्य प्रयोगाभावे देवदत्ताय रोचते मोदकः पथीति वाक्ये पथ संप्रदान संज्ञा स्यात्। रुच धातु योगे चतुर्थी स्यात् इति सूत्रार्थः स्यात्। अत्र वाक्ये रुच धातुः प्रयोगो वर्तते। अतः यथा देवदत्ताय इत्यत्र चतुर्थी भवति तथैव पथि इत्यत्रापि चतुर्थी स्यात्। परंतु सूत्रे प्रियमाण पदस्य प्रयोगात् प्रियमाणस्य एव संप्रदान संज्ञा भवति। देवदत्ताय रोचते मोदकः पथि इति वाक्ये देवदत्तस्य प्रियमाणत्वं न तु पथः। अतः पथः संप्रदान संज्ञा न भवति, परंतु पथिन शब्दात् अधिकरणे सप्तमी विधेया। प्रियमाण पदाभावेपि पथिन शब्दस्य संप्रदान संज्ञा स्यात् इति पुनरपि शंका गच्छति। सूत्रे प्रियमाण पदस्य प्रयोगाभावेपि पथिन शब्दस्य संप्रदान संज्ञा न स्यात्। यतोहि रुच धातु योगे विषयता संबंधेन प्रीत्याश्रय पथिन शब्दस्य संप्रदान संज्ञा प्राप्ता। आधारतया विवक्षायां तस्य अधिकरण संज्ञा प्राप्ता। संबंधत्वेन प्राप्तायाः षष्ट्याः बाधनाय संप्रदान संज्ञा चरितार्थ। अतः क्रियाजनकत्व विवक्षायां परत्वात् अधिकरण संज्ञा संप्रदान संज्ञां बाधते। अतः पथिन शब्दस्य सप्तमी विभक्ति भवति। एतदर्थं प्रियमाण पदस्य उपदेशो न कर्तव्य इति शंका। अत्र समाधानं क्रियते। वस्तुतः प्रियमाण पदस्य प्रयोगाभावे देवदत्तं रोचते मोदकः पथि इति प्रयोगापत्तिः स्यात्। अर्थात देवदत्तस्य कर्म संज्ञा भविष्यति न तु संप्रदान संज्ञा। प्रियमाण पदस्य भावे तु फलाश्रयत्वेन प्रीत्याश्रयस्य विवक्षितस्य देवदत्तस्य संप्रदान संज्ञा भवति। एवं च संप्रदान संज्ञा कर्म संज्ञां बाधते, परंतु प्रियमाण शब्द प्रयोगे तु संप्रदान संज्ञायाः अपवादत्वात् कर्म संज्ञां बाधते। सर्वेषां धातूनां योगे फलाश्रयस्य कर्म संज्ञा भवति। अतः रुच धातु योगेपि फलाश्रयस्य कर्म संज्ञैव स्यात्। एवं च संप्रदान संज्ञायाः अभावात् निरवकाश विधि भवति। निरवकाश विधिः अपवादः। संप्रदान संज्ञायाः अपवादत्वात् कर्म संज्ञायाः बाधो भवति। अतः फलाश्रयस्य अर्थात प्रीत्याश्रयस्य देवदत्तस्य संप्रदान संज्ञा भवति। इत्थं रुच्यर्थानां प्रियमाणः इति सूत्रं व्याख्यातम्। अधुना पाठस्य सारांशः उपस्थाप्यते। संप्रदान संज्ञा विधायकं सूत्रमिदं कर्म संज्ञायाः अपवादभूतम् इदं सूत्रम्। रुच्यर्थानां धातूनां योगे प्रियमाणस्य संप्रदान संज्ञा भवति। लस धातुः न रुच्यर्थकः। अतः भक्तिम् अभिलष्यति हरिः इत्यत्र हरेः संप्रदान संज्ञा न भवति। अन्यकर्तृकाभिलाषः रुचिधात्वर्थः। सूत्रे प्रियमाण पदग्रहणात् देवदत्ताय रोचते मोदकः पथि इति वाक्ये पतः संप्रदान संज्ञा न भवति इति सम्।